विहाय सकतिर्ज्योतिर्सुरुचिर्हुतभुग्विभुः रविर्विरोचनः सूर्यः सवितारविलोचनः अनन्तो हुतभुग्भोक्ता सुखदो नैकजोग्रजः अनिर्विण्णः सदा मर्षे लोकाधिष्ठानवद्भुतः सनातनतमः कपिलः कपिरव्ययः स्वस्ति नः स्वस्ति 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 भुक् स्वस्ति दक्षिणः अरौधः कुण्डले चक्रे विक्रम्योनिदशासनः शब्दादिगः शब्दसः शिशिरः शर्वरीकरः अक्रूरप्रेषदो दक्षो दक्षिणक्षमिणाम्बरः विद्वत्तमो वीतभयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपोऽनन्तश्रीर्जितमन्युर्भयापः चतुरस्रो गभीरात्मा विदिशो व्यादिशो